हस्तो प्रक्षाल्य गोविन्दाय नमः। यः स्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचि। ॐ पुण्डरीकाक्ष पुनातु पुण्डरीकाक्ष पुनातु पुण्डरीकाक्ष पुनातुः। ॐ केन्द्रमणि महामाहे देवते समन्विते तिष्ठदेवी शिखामध्ये तेजवृद्धिं कुरु मे। ब्रह्मवाक्यसहस्रेण शिववाक्यशतेन च विष्णुर्नाम सहस्रेण श्रीशाग्रन्थिं करोम्यहम् इति सुखवन्दनं कारये। अब यताबाट पुष्प टोक्रा हातमा लिएर पहिला प्रतिज्ञा सङ्कल्प गर्नु। पुष्प टोक्रा हातमा लिएर प्रतिज्ञा सङ्कल्प गर्नु। पुष्प टुक्रा, पुष्पको टुक्रा चाहिँ ल्याउनु तलबाट। ॐ तत्सदः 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 पूर्वौच्चारिकसङ्कल्पसिद्धिरस्तु। धृतकौशिकगोत्रोत्पन्नानां विप्रवरान्वितानां शुक्लयजुर्वेद माध्यन्तनीयसाहाध्यायिनः अमुक अमुक नाम सर्वो अहं मम। सबैजनाले मम भन्ने। अमुक अमुक नाम सर्वोऽहं मम समस्त परिवाराणां मुख्य यजमान भूतोऽहं मम धृतकौशिकगोत्र उत्पन्नोऽहं मम गोविन्दप्रसाद सर्वोऽहं मम अस्माकं समस्त परिवाराणां मनवाञ्छित फलप्राप्त्यर्थं मम समस्त मनवाञ्छित सिद्धिपूर्वकं मम श्रीः श्रुति स्मृति पुराणोक्त फलप्राप्त्यार्थं गोदान कल्पोक्त फलप्राप्तिद्वारा स एकाविंशति पुरुषैः सह गौरव संख्याकयुधा अविधिलोक विष्णुलोक प्राप्तिः प्रयोजना श्री परमेश्वर प्रीत्यर्थं यथाशक्त अलङ्कृतं यज्ञान्त गौदानं च वयं करिष्यामहे। र यसो गणपतिलाई नमस्कार गर्ने। ॐ लम्बोदरं परमसुन्दरमेकदन्तं रक्ताम्बराचिनयन परमं पवित्रम् उद्यादिवाकरणिवोज्ज्वलकायकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। ॐ सिद्धिविनायकाय गं गणपतये नमः। ध्यानार्थे पुष्पं च समर्पयामि पूजयामि। ती किलाको फेदमा राखिदिने। अब चन्दन अक्षताले गौको पूजन गराउने। ॐ महासोमधेन सोम अर्वन्तमासगुं सोम विरण्कर्मन्दरादे साधन्यं विदधगुं सभेयं पितृश्रवणं यो ददासु तस्मै। नमो भोक्त श्रीमतीभ्य सौरभी देवता नमो ब्रह्मसुराभ्यश्च पवित्राभ्यो नमो नमः। या लक्ष्मी सर्वभूतानां सर्वदेवा व्यवस्थिता धेनुरूपेण सा देवी मम पापं व्यगोहतु। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। ॐ गौरी नमः ॐ गौरी नमः ॐ गौरी नमः। ब्राह्मणान् सम्पूज्य। अब गौदान दिने ब्राह्मणलाई टिका लगाइदिने, वरण गरिदिने। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। हातमा केही भेटी पनि दिनुहोस्। तत्पश्चात अब गौलाई आह्वान गरिदिनु। ॐ महागौरी नमः। आवहितो भव इहा गच्छ इहा दिशा मम पूजं करोमि तावतं सुस्थिरो भव सुवरदो भव सुप्रसन्न भव। आवाहनम् आसनं च समर्पयामि। एउटा पुष्प टुक्रा आसन राखिदिने। आसनं समर्पयामि। अब पञ्चोपचारले पूजन गर्नु। पहिला पादयोः पाद्यं समर्पयामि, हस्तयो अर्घ्यं समर्पयामि, मुखे आचमनीयजलं समर्पयामि, सर्वाङ्गे स्नानीयजलं समर्पयामि, पयः पञ्चामृतस्नानं समर्पयामि, पुनः शुद्धोदकस्नानं च समर्पयामि, वस्त्रं समर्पयामि, वस्त्रं समर्पयामि। अब अङ्ग अङ्गको अक्षताले सबैजनाले पूजन गर्दै जानु। अब सबैभन्दा पहिला निधारमा पूजन गरिने। ॐ ललाटे देव्यै नमः। गन्धाक्षतपुष्पाणि समर्प। ॐ नासापुटयो। अब नाकको टुप्पामा नासापुटयो कमलासुराभ्यां नमः। गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। अब कानमा ॐ अश्विनी कुमाराभ्यां नमः। गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। अब आँखामा ॐ शशिभास्कराभ्यां नमः। गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। अब दाँतमा एकोनपञ्चश वायुभ्यो नमः। गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। अब जिब्रोमा ॐ जीवां वरुणाय नमः। गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। अब मुखैमा। ओम सरस्वत्यै नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। गर्न यो होला टाउको पछिल्लो भागमा मासपक्षाभ्यां नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। कुक्षो कम्मरमा ओम सप्तविंशतिवृक्षेभ्यो नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। उरसि भनेको छातीमा ओम साध्येभ्यो नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। चतुष्पादेषु चारैवटा पाउमा ओम धर्माय नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। जङ्गयो घुँडामा ओम सायङ्कालाय नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। ओष्ठयो ओठमा सन्ध्याभ्यां नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। ग्रीवायाम् अब छातीको पछिल्लो भाग ओम इन्द्राय नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। कण्ठे भनेको नि घाँटीमै हो। ओम रुद्रेभ्यो नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। अब सिंहको भेदमा सिंहमुने ब्रह्मा विष्णुभ्यां नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। अब सिंहको टुप्पामा ओम सर्वतीर्थेभ्यो नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। अब शिरोमध्ये शिरको मध्य भागमा ओम महादेवाय नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। शिरोमध्ये खुरको मध्य भागमा गन्धर्वेभ्यो नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। अब खुरको टुप्पामा ओम पन्नगेभ्यो नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। अब गाईका पछिल्लो भागमा पृष्ठे एकादश रुद्रेभ्यो नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। सर्वसन्धिषु सबै शरीरका अङ्गहरू जोडिएका ठाउँमा अष्टभ्यो नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। श्रोणितले गाईको पितृभ्यो नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। कोष्ठलोमसो कोष्ठको ढुङ्गामा सूर्यरश्मिभ्यो नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। अब मूत्रेषु पछिल्लो भागमा जाह्नवी नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। ओम गोमये यमुनाय नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। क्षीरे दुधमा ओम सरस्वती नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। सर्पिषु पनि तिनै हो। ओम हुताशनाय नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। दधिषु पनि तिनै हो। ओम गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। रोमकूपेषु सबै रौँ 33 कोटि देवताभ्यो नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। औदाय अब भुँडीमा पृथिव्यै नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। चारैवटा थुनमा ओम चतुसागरेभ्यो नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। अब दाहिने भागमा ओम कुबेराय नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। अब देब्रे भागमा ओम वरुणाय नमः गन्धाक्षतपुष्पाणि समर्पयामि पूजयामि। अब प्रार्थना गर्ने। ओम यज्ञसाधनभूताय विश्वसंसगौगणासिनिः विश्वरूपधरो देव प्रियता मया गवान् चतुर्मुखस्य या लक्ष्मीधनदत्तता या लक्ष्मी सर्वलोकानां साधे निर्वदाष्टमी साक्षात् गङ्गा गोमूत्री गोमहे यमुना तथा सर्वपापहरा धेनु तस्मात् सन्दीपयत्समे। अब परिक्रमा गरिदिने। यानि तानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्त प्रपत्तिरा पदे पदे। ओम जे तीर्थानि प्रचरन्ति शिलाहतानि गङ्गिणः तेषां सहस्रयो जने बधन्वानि तन्मते। सप्ताशासं परिधयत्रिः सप्तसमिधः कृताः देवा चतुष्टन्तं भवन्तं पुरुषं पशुं यानि कानि पापानि ब्रह्महत्यासनानि च तानि तानि प्रणश्यन्ति प्रदक्षिणा पदे पदे। परिक्रमा भइसकेपछि अब पुच्छर समातेर तर्पण गरिदिने। जनेउलाई बाहिर निकाल्नुपर्छ। सबै।